ॐ श्री गुरुभ्यो नमः। ॐ श्री गुरुभ्यो नमः। ॐ श्री कृष्णाय परमात्मने नमः। ॐ श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। Verse 6, chapter 3, 6th verse we are learning. Okay. कर्मेन्द्रियाणि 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 संयम्य संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य। Can you repeat 3 times? Yes, ma'am. कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य कर्मेन्द्रियाणि संयम्य य आस्ते य आस्ते मनसा स्मरण मनसा स्मरण य आस्ते मनसा स्मरण य आस्ते मनसा स्मरण य आस्ते मनसा स्मरण 3 times. य आस्ते मनसा स्मरण य आस्ते मनसा स्मरण य आस्ते मनसा स्मरण कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण कर्मेन्द्रियाणि संयम्य संयम्य य आस्ते मनसा स्मरण कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण. Here na is light one only. Okay, not the stressed one. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरण 3 times. Ma'am, is it samyamya? Is it sanyamya or Sanyamya. See, you can say anything like sanyamya or samyamya. That complete ma we will not say. Okay. So sanyamya or samyamya also it will be fine, but sanyamya we will say. Okay. In past, no, it will come like that. Okay. But la sound should not come. This that sanyamya, sanyamya. Okay. Okay. Ma'am, 3 times. 3 times. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् कर्मेन्द्रियाणि Manasa smaran. See, it's not like in English we speak ending will be n means n. No. See, it is some manasa smarana. Smarana. We are not abruptly stopping smaran. Smaran is not in Sanskrit. We do not have that. Okay. Smarana. That stop like that. Okay. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन्. Very good. इंद्रियार्थान् विमूढात्मा इंद्रियार्थान् इन्द्रियार्थान् इंद्रियार्थान् मूढात्मा
मूढात्मा इन्द्रियार्थान् विमूढात्मा इन्द्रियार्थान् विमूढात्मा मूढात्मा इन्द्रियार्थान् विमूढात्मा इन्द्रिया इन्द्रियार्थ see मूढात्मा atma इन्- is ragam is there, so that dirgham is there. Okay, indriyarthan vimudhatma इन्द्रियार्थान् विमूढात्मा 3 times. इन्द्रियार्थान् विमूढात्मा इन्द्रियार्थान् विमूढात्मा Mithya. इन्द्रियार्थान् 3 times over. Yes. One more time you tell. इन्द्रियार्थान् विमूढात्मा मिथ्याचारः मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते. I am not separating this because charaha, if you practice, again it will be mistake. Mithya sa uchyate. Okay, so half Yes, should be. मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते Another 3 times. मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते Mithya is the test one. Okay, the sound is that test one. Okay, mithyachara sa uchyate. मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते One more 2 times. मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते मिथ्याचारः स उच्यते. Very good. Okay. इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. One more time. इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. Okay. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. Very good. मिथ्याचारः स उच्यते. मिथ्याचारः स उच्यते. Very good. Now I will read completely and then you repeat 3 times. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते.
कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते. Very good. Okay. Hari Om Tat Sat.